श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 28 सर्गः। सारणस्य वचः श्रुत्वा रावणं राक्षसाधिपं बलमादित्य तत्सर्वं शुको वाक्यमथाब्रवीत्। स्थितान् पश्यसि यानेतान् मत्तानिव महाद्विपान् न्यग्रोधानिव गाङ्गेयान् सालान् हैमवतानिव। ये ते दुष्प्रसहाराजन् बलिनः कामरूपिणः दैत्यदानवसङ्काशाः युद्धे देवपराक्रमाः। येषां कोटिसहस्राणि नवपञ्च च सप्त च तथा शङ्खसहस्राणि तथा बृन्दशतानि च। एते सुग्रीवसचिवाः किष्किन्धानिलयाः सदा। हरयो देवगन्धर्वैः उत्पन्नाः कामरूपिणः। यौ तौ पश्यसि तिष्ठन्तौ कुमारौ देवरूपिणौ मैन्दश्च द्विविधश्चोभौ ताभ्यां नास्ति समो युधि। ब्रह्मणा समनुज्ञातौ अमृतप्रासिनावुभौ आशंसेते युधा लङ्कां ये तौ मर्दितुमोजसा। यं तु पश्यसि तिष्ठन्तं प्रभिन्नमिव कुञ्जरं यो बलात् क्षोभयेत् क्रुद्धः समुद्रमपि वानरः। एषोऽभिगन्ता लङ्कायाः वैदेह्यास्तव च प्रभो येनं पश्य पुरा दृष्टं वानरं पुनरागतम्। ज्येष्ठः केसरिणः पुत्रः वातात्मज इति श्रुतः हनुमानिति विख्यातः लङ्घितो येन सागरः। कामरूपी हरिश्रेष्ठः बलरूपसमन्वितः अनिवार्यगतिश्चैव यथा सततगः प्रभुः। उद्यन्तं भास्करं दृष्ट्वा बालः किल बुभुक्षितः 3 योजनसहस्रं तु अध्वानम् अवतीर्य हि। आदित्यम् आहरिष्यामि न मे क्षुत् प्रतियास्यति इति सञ्चिन्त्य मनसा पुरैष बलदर्पितः अनाधृष्यतमं देवम् अपि देवर्षिदानवैः अनासाद्यैव पतितः भास्करोदयने गिरौ। पतितस्य कपेरस्य हनुरेकाशिलातले किञ्चिद्भिन्ना दृढहनोः हनुमानेष तेन वै। सत्यमागमयोगेन ममैष विदितो हरिः नास्य शक्यं बलं रूपं प्रभावो वापि भाषितुम्। एष आशंसते लङ्कां एको मर्दितुमोजसा यश्चैषोऽनन्तरः शूरः श्यामः पद्मनिभेक्षणः इक्ष्वाकूणामतिरथः लोके विख्यातपौरुषः यस्मिन्न चलते धर्मः
यो धर्मं नातिवर्तते यो ब्राह्ममस्त्रं वेदांश्च वेदविदां वरः यो भिन्द्याद्गगनं बाणैः पर्वतानपि दारयेत् यस्य मृत्योरिव क्रोधः शक्रस्येव पराक्रमः यस्य भार्या जनस्थानात् सीता चापहृता त्वया स एष रामः त्वां योद्धुं राजन् समभिवर्तते यस्यैष दक्षिणे पार्श्वे शुद्धजाम्बूनदप्रभः विशालवक्षास्ताम्राक्षः नीलकुञ्चितमूर्धजः एषोऽस्य लक्ष्मणो नाम भ्राता प्राणसमः प्रियः नये युद्धे च कुशलः सर्वशास्त्रविशारदः अमर्षि दुर्जयो जेता विक्रान्तो बुद्धिमान् बली रामस्य दक्षिणो बाहुः नित्यं प्राणो बहिश्चरः न ह्येष राघवस्यार्थे जीवितं परिरक्षति एषैवाशंसते युद्धे निहन्तुं सर्वराक्षसान् यस्तु संयमसौ पक्षं रामस्याश्रित्य तिष्ठति रक्षोगणपरिक्षिप्तः राजा ह्येष विभीषणः श्रीमता राजराजेन लङ्कायाम् अभिषेचितः त्वामेव प्रतिसंरब्धः युद्धायैषोऽभिवर्तते यं तु पश्यसि तिष्ठन्तम् मध्ये गिरिमिवाचलं सर्वशाखामृगेन्द्राणां भर्तारमपराजितम् तेजसा यशसा बुद्ध्या ज्ञानेनाभिजनेन च यः कपीन् अतिबभ्राज हिमवानिव पर्वतान् किष्किन्धां यः समध्यास्ते गुहां स गहनद्रुमां दुर्गां पर्वतदुर्गस्थां प्रधानैः सह यूथपैः यस्यैषा काञ्चनीमाला शोभते शतपुष्करा कान्ता देवमनुष्याणां यस्यां लक्ष्मीः प्रतिष्ठिता एतां च मालां तारां च कपिराज्यं च शाश्वतम् सुग्रीवो वालिनं हत्वा रामेण प्रतिपादितः शतं शतसहस्राणां कोटिमाहुर्मनीषिणः शतं कोटिसहस्राणां शङ्ख इत्यभिधीयते शतं शङ्खसहस्राणां महाशङ्ख इति स्मृतः महाशङ्खसहस्राणां शतं बृन्दमिति स्मृतम् शतं बृन्दसहस्राणां महाबृन्दमिति स्मृतं महाबृन्दसहस्राणां शतं पद्ममिति स्मृतम् शतं पद्मसहस्राणां महापद्ममिति स्मृतं महापद्मसहस्राणां शतं खर्वमिहोच्यते शतं खर्वसहस्राणां महाखर्वमिहोच्यते महाखर्वसहस्राणां समुद्रम् अभिधीयते शतं समुद्रसाहस्रं ओघ इत्यभिधीयते शतमोघसहस्राणां महौघ इति विश्रुतः
एवं कोटिसहस्रेण शङ्खानां च शतेन च महाशङ्खसहस्रेण तथा बृन्दशतेन च महाबृन्दसहस्रेण तथा पद्मशतेन च महापद्मसहस्रेण तथा खर्वशतेन च समुद्रेण शतेनैव महौघेन तथैव च येष कोटिमहौघेन समुद्रसदृशेन च विभीषणेन सचिवैः राक्षसैः परिवारितः सुग्रीवो वानरेन्द्रस्त्वां युद्धार्थम् अभिवर्तते। महाबलवृतो नित्यं महाबलपराक्रमः इमां महाराज समीक्ष्य वाहिनीम् उपस्थितां प्रज्वलितग्रहोपमां ततः प्रयत्नः परमो विधीयतां यथा जयः स्यात् न परैः पराजयः। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 28 सर्गः।